ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुधृष्टशीलाङ्कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तथा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक् त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तथा त्वनर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृते विभोस्दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तदिद्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिः कृता यदग्रही नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्यभटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च
प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूविधतदालसदष्टबाहुः तस्मै वरन्दति दधाञ्च वधूमसक्सिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्त्वऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरुधतस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेनविषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमध तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽधलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरधसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथने समरे विचित्रं शत्रुरपि भ्रममपास्य गतः पतन्ते त्वत्सेवनेन दितिरिन्द्रवधोत्यतापि तान् प्रत्युदेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।